नमस्सर्वेभ्यः। प्रतिदिनं श्रूयतां मूलं कार्यक्रमे सर्वेषां स्वागतम्। ओंकारेण प्रारम्भं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्तिसमन्वितम्। वर्गविवरणानि एवं सन्ति। यदा प्रतिदिनं कुर्मः तथैव अद्यापि 8 श्लोकान् शृण्मः। प्रथमवारं केवलं शृणुमः म्यूट् मध्ये स्थित्वा। अनन्तरं श्लोकस्थानि पदानि पश्यामः। अनन्तरं द्विवारं पुनः शृणुमः, अनुवदामः च। अद्य कहूट् क्रीडामपि क्रीडामः। एकां लघु क्रीडां क्रीडामः। यस्य ज्ञानदया सिन्धोः अगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रियै चामृताय च। इदानीं श्लोकान् प्रति गच्छामः। ह्यस्तनवर्गस्य अन्तिमं श्लोकम् एकवारं पुनः पश्यामः, शृण्मः। लाक्षाराक्षाजतुक्लीबे यावो लक्तो द्रुमामयः लवङ्गं देवकुसुमं श्रीसंयमथजायकम्। अत्र वयम् अन्तिमं पदमस्ति जायकम्। सुगन्धद्रव्यभेदः इति अर्थे जायकमस्ति खलु। तस्य पदस्य अर्थे अद्यापि कालीयकञ्च कालानुसार्यं च समार्थकम् वंशिका गुरुराजार्हलोहकृमिजजोऽङ्गकम्। अत्र जायकं दृष्टवन्तः। समान अर्थे सुगन्धद्रव्यभेदः, समानार्थे अद्यतनश्लोके कालीयकं कालानुसार्यं द्वौ शब्दौ स्तः। अत्र कालीयकम् इति अकारान्त नपुंसकलिङ्ग कालीयक मूलशब्दः। कालानुसार्यम् अकारान्त नपुंसकलिङ्ग कालानुसार्य मूलशब्दः। अनन्तरम् अनुवर्तिनां पदानाम् अर्थः समानः। अगरु इति अर्थे प्रथमं समार्थकः इति अकारान्त त्रिलिङ्गपदमस्ति। मूलशब्दः समार्थक इति। अनन्तरं वंशका आकारान्त नपुंसकलिङ्ग वंशका इति मूलशब्दः। अनन्तरं अगुरु उकारान्त नपुंसकलिङ्ग अगुरु मूलशब्दः। राजार्हम् इति अकारान्त नपुंसकलिङ्ग राजार्ह मूलशब्दः। अनन्तरं लोहम् अकारान्त नपुंसकलिङ्ग लोह मूलशब्दः।
कुमिजं कृमिजं कृमिजम् इति अकारान्त नपुंसकलिङ्ग कृमिज मूलशब्दः। अनन्तरं जोङ्गकम् अकारान्त नपुंसकलिङ्ग जोङ्गक मूलशब्दः। पुनः द्विवारं शृणुमः अनुमदामः च। कालीयकं च कालानुसार्यं चाथ समार्थकम् वंशिका गुरुराजार्हलोहकृमिजजोऽङ्गकम्। अत्र समार्थकः वंशका, अत्र वंशिका इति श्रूयते किन्तु वंशका इति शब्दः। अगुरु राजार्हं लोहं कृमिजं जोङ्गकम् एतेषां पदानाम् अर्थः अगुरु अगरु। अनन्तरं एकवारं पुनः शृणुमः। कालीयकं च कालानुसार्यं चाथ समार्थकम् वंशिका गुरुराजार्हलोहकृमिजजोऽङ्गकम्। काला गुर्वगुरुस्यात् मङ्गल्या मल्लिगन्धियते यक्षधूपस्सर्जरसः रालसर्वरसावपि। श्लोकस्थानि पदानि पश्यामः। प्रथमं कालागुरु इति उकारान्त नपुंसकलिङ्ग कालागुरु मूलशब्दः। अर्थः अस्ति कालागुरु। अगुरु अपि उकारान्त नपुंसकलिङ्ग अगुरु मूलशब्दः। तस्य पदस्य अर्थः अपि कालागुरु। कालागुरु अगुरु समानार्थक पदानि पदे। अनन्तरं मङ्गल्या आकारान्त नपुंसकलिङ्ग मङ्गल्या मूलशब्दः। तस्य पदस्य अर्थः अपि मङ्गल्या एव। मङ्गल्या पदस्य अर्थे अन्य पदमस्ति मल्लिगन्धि इकारान्त नपुंसकलिङ्ग मल्लिगन्धि मूलशब्दः। अनन्तरं रालः इति अर्थे प्रथममस्ति यक्षधूपः अकारान्त पुंलिङ्ग यक्षधूप मूलशब्दः। अनन्तरं सर्जरसः अकारान्त पुल्लिङ्ग सर्जरस मूलशब्दः। रालः इति अकारान्त पुंलिङ्ग राल मूलशब्दः। पदस्य अर्थः अपि रालः एव। सर्वरसः अकारान्त पुंलिङ्ग सर्वरस मूलशब्दः। पदचतुष्टयमस्ति। अर्थः अस्ति रालः यक्षधूपः सर्जरसः रालः सर्वरसः। पुनः द्विवारं शृणुमः अनुवदामः च। काला गुर्वगुरुस्यात् मङ्गल्या मल्लिगन्धियते यक्षधूपस्सर्जरसः रालसर्वरसावपि। काला गुर्वगुरुस्यात् मङ्गल्या मल्लिगन्धियते यक्षधूपस्सर्जरसः रालसर्वरसावपि। अग्रे गच्छामः। बहुरूपोऽप्यथवृकधूपकृत्रिमधूपकौ तुरुष्कः पिण्डकस्यूहः यावनोऽप्यथ पायसः। श्लोकस्थानि पदानि पश्यामः। रालः इति अर्थे एकम् इतोपि अन्यः पदः अस्ति बहुरूपः अकारान्त पुंलिङ्ग बहुरूप मूलशब्दः। अनन्तरं वृकधूपः अकारान्त पुंलिङ्ग वृकधूप मूलशब्दः। तस्य पदस्य अर्थः दशाङ्गादिधूपः। तस्य अर्थे अन्यः शब्दः अस्ति कृत्रिमधूपकः।
अकारान्त पुंलिंग कृत्रिम धूपक मूलशब्दः। वृकधूपः कृत्रिम धूपकः एतयोः अर्थः दशाङ्गादिधूपः। अनन्तरं तुरुष्कः अकारान्त पुंलिंग तुरुष्क मूलशब्दः। तस्य पदस्य अर्थः अस्ति सिल्हाख्यगन्धद्रव्यम्। सिल्हाख्य इति एकः वृक्षः इति चिन्तयामि, वृक्षस्य नाम इति चिन्तयामि। सिल्हाख्यगन्धद्रव्यम् तस्य पदस्य अर्थः तस्य पदस्य अर्थे अन्यानि पदानि पिण्डकः अकारान्त पुंलिंग पिण्डक मूलशब्दः, सिल्हः अकारान्त पुंलिंग सिल्ह मूलशब्दः, यावनः अकारान्त पुंलिंग यावन मूलशब्दः, तुरुष्कः पिण्डकः सिल्हः यावनः। पदचतुष्टयम् अर्थः अस्ति सिल्हाख्य गन्धद्रव्यम्। अनन्तरम् अन्तिमं पदमस्ति पायसः अकारान्त पुंलिंग पायस मूलशब्दः। पायसः इत्युक्ते सरलद्रवः। पुनः द्विवारं शृणुमः, अनुवदामः च। बहुरूपोऽप्यथवृकधूपकृत्रिमधूपकौ तुरुष्कः पिण्डकस्यूहः यावनोऽप्यथ पायसः। बहुरूपोऽप्यथवृकधूपकृत्रिमधूपकौ तुरुष्कः पिण्डकस्यूहः यावनोऽप्यथ पायसः। अत्र वृकधूपः कृत्रिमधूपकः इत्युक्ते काम्पौण्ड् पर्फ्यूम् इति चिन्तयामि आङ्ग्लभाषायाम्। क्षम्यताम्। श्रीवासो वृकधूपोऽपि श्रीवेष्टसरलद्रवो मृगनाभिर्मृगमदः कस्तूरी चाथकोलकम्। श्लोकस्थानि पदानि पश्यामः। श्रीवासः अकारान्त पुंलिंग श्रीवास मूलशब्दः। श्रीवासः इत्युक्ते सरलद्रवः। वृकधूपः एतस्य पदस्य अर्थः वयं दृष्टवन्तः गतश्लोके, किन्तु अन्यः अर्थः अपि अस्ति सरलद्रवः। वयं दशाङ्ग गन्धद्रवः इति दृष्टवन्तः गतश्लोके। अन्यः अर्थः अस्ति सरलद्रवः। अनन्तरं श्रीवेष्टः अकारान्त पुंलिंग श्रीवेष्ट मूलशब्दः, समानार्थः सरलद्रवः। सरलद्रवः पदस्य अर्थः अपि समानम्, अकारान्त पुंलिंग सरलद्रव मूलशब्दः। श्रीवासः वृकधूपः श्रीवेष्टः सरलद्रवः। गतश्लोके पायसः इति अपि दृष्टवन्तः, तस्य अर्थः अपि सरलद्रवः। अनन्तरं कस्तूरी इति अर्थे मृगनाभिः इकारान्त पुंलिंग मृगनाभि मूलशब्दः, मृगमदः अकारान्त पुंलिंग मृगमद मूलशब्दः। अर्थः अस्ति कस्तूरी मृगनाभिः मृगमदः। अनन्तरं कस्तूरी पदस्य अर्थः समानः अर्थः, ईकारान्त स्त्रीलिंग कस्तूरी मूलशब्दः। अनन्तरं कोलकम् अकारान्त नपुंसकलिंग कोलक मूलशब्दः। कोलकम् इत्युक्ते फलकर्पूरः। पुनः द्विवारं शृणुमः, अनुवदामः च। श्रीवासो वृकधूपोऽपि श्रीवेष्टसरलद्रवो मृगनाभिर्मृगमदः कस्तूरी चाथकोलकम्। श्रीवासो वृकधूपोऽपि श्रीवेष्ट
श्वेष्टसरलद्रवौ मृगनाभिर्मृगमदः कस्तूरी चार्थकोलकम् कङ्कोलकम् कोशफलम् अथ कर्पूरमस्त्रियाम् घनसारश्चन्द्रसंज्ञः पिताभ्रो हिमवालुका। अत्र कक्कोलकम् अकारान्त नपुंसकलिङ्ग कक्कोलक मूलशब्दः अर्थः अस्ति फलकर्पूरः। वयं गतश्लोके अन्तिमपदं कोलकम् इति दृष्टवन्तः। तस्य पदस्य अर्थः अपि समानः फलकर्पूरः। अन्य पदानि पश्यामः अन्यानि तस्मिन् अर्थे कक्कोलकं कोशफलम् इति अपि फलकर्पूरः अर्थे। अकारान्त नपुंसकलिङ्ग द्वौ अपि कक्कोलक मूलशब्दः कोशफल मूलशब्दः कोशफलम् इति कक्कोलकम्। अनन्तरं कर्पूरः अकारान्त पुल्लिङ्गं वा नपुंसकलिङ्गं वा द्वयोः लिङ्गयोः भवितुम् अर्हति। कर्पूर मूलशब्दः। घनसारः अकारान्त पुंलिङ्ग घनसार मूलशब्दः। चन्द्रसंज्ञः अकारान्त पुंलिङ्ग चन्द्रसंज्ञ मूलशब्दः। सिताभ्रः अकारान्त पुंलिङ्ग सिताभ्र मूलशब्दः। हिमवालुका आकारान्त स्त्रीलिङ्ग हिमवालुका मूलशब्दः। कर्पूरम् इति अर्थे कर्पूरः अत्र कर्पूरः नपुंसकलिङ्गम् अपि भवितुमर्हति। नपुंसकलिङ्गे कर्पूरं भवति। कर्पूरः कर्पूरं घनसारः चन्द्रसंज्ञः सिताभ्रः हिमवालुका पञ्चपदानि सन्ति अत्र कर्पूरम् इति अर्थे। पुनः द्विवारं शृण्मः अनुमदामः च। कङ्कोलकम् कोशफलम् अथ कर्पूरमस्त्रियाम् घनसारश्चन्द्रसंज्ञः पिताभ्रो हिमवालुका। कङ्कोलकम् कोशफलम् अथ कर्पूरमस्त्रियाम् घनसारश्चन्द्रसंज्ञः पिताभ्रो हिमवालुका। गन्धसारो मलयजः भद्रश्रीश्चन्दनोस्त्रियाम् तैलपर्णिकगोशीर्षे हरिचन्दनमस्त्रियाम्। पदानि पश्यामः। गन्धसारः चन्दनः इति अर्थे अकारान्त पुंलिङ्ग गन्धसार मूलशब्दः। चन्दन इति अर्थे अन्यानि पदानि पश्यामः। मलयजः अकारान्त पुंलिङ्ग मलयज मूलशब्दः। भद्रश्री ईकारान्त स्त्रीलिङ्ग भद्रश्री मूलशब्दः। अनन्तरं चन्दनः समानार्थः चन्दनः अकारान्त पुंलिङ्गं वा नपुंसकलिङ्गं वा भवितुम् अर्हति। चन्दन मूलशब्दः। गन्धसारः मलयजः भद्रश्री चन्दनः पदचतुष्टयमस्ति तत्र चन्दनं चन्दनः इति अर्थे। अनन्तरं तैलपर्णिकम् अकारान्त नपुंसकलिङ्ग तैलपर्णिक मूलशब्दः चन्दन विशेषः इति अर्थे। तैलपर्णिकं गोशीर्षम् इति अपि अकारान्त नपुंसकलिङ्ग गोशीर्ष मूलशब्दः। अनन्तरं हरिचन्दनः अपि अकारान्त नपुंसकलिङ्गं वा पुल्लिङ्गं वा हरिचन्दन मूलशब्दस्य रूपमस्ति। समान अर्थे चन्दन विशेषः। पुनः द्विवारं शृणुमः अनुवदामः च। अत्र चन्दन विशेषः इति अर्थे तैलपर्णिकं गोशीर्षं हरिचन्दनः। गन्धसारो मलयजः भद्रश्रीश्चन्दनोस्त्रियाम्
तैलपर्णिकगोशीर्षे हरिचन्दनमस्त्रियाम् गन्धसारो मलयजः भद्रश्रीश्चन्दनोऽस्त्रियाम् तैलपर्णिकगोशीर्षे हरिचन्दनमस्त्रियाम् तिलपर्णीतु पत्राङ्गम् रञ्जनम् रक्तचन्दनम् कुचन्दनम् चाथ जाती कोशजाती फले समे। पदानि पश्यामः। तिलपर्णी ईकारान्त स्त्रीलिङ्ग तिलपर्णी मूलशब्दः अर्थः अस्ति रक्तचन्दनः। रक्तचन्दनः इति अर्थे अन्यानि पदानि सन्ति तत्र। पत्राङ्गम् अकारान्त नपुंसकलिङ्ग पत्राङ्ग मूलशब्दः। रञ्जनम् अकारान्त नपुंसकलिङ्ग रञ्जन मूलशब्दः। रक्तचन्दनम् अकारान्त नपुंसकलिङ्ग रक्तचन्दन मूलशब्दः। कुचन्दनम् अकारान्त नपुंसकलिङ्ग कुचन्दन मूलशब्दः रक्तचन्दनम् इति अर्थे। तिलपर्णी पत्राङ्गम् रञ्जनम् रक्तचन्दनं कुचन्दनम् एतेषां पदानाम् अर्थः रक्तचन्दनः। अनन्तरं जाति कोशम् जाति फलम् इति अर्थे अकारान्त नपुंसकलिङ्ग जाति कोश मूलशब्दः। जाति फलम् अकारान्त नपुंसकलिङ्ग जाति फल मूलशब्दः। जाति कोशं जाति फलम्। अनन्तरं रक्तचन्दनः इति अर्थे तिलपर्णी पत्राङ्गं रञ्जनं रक्तचन्दनं कुचन्दनं। पुनः द्विवारं शृण्मः अनुमतामः च। तिलपर्णीतु पत्राङ्गम् रञ्जनं रक्तचन्दनं कुचन्दनं चाथ जाती कोशजाती फले समे। तिलपर्णीतु पत्राङ्गम् रञ्जनं रक्तचन्दनं कुचन्दनं चाथ जाती कोशजाती फले समे। अग्रे गच्छामः। कर्पूरागरुकस्तूरी कक्कोलैर्यक्षगर्दभः गात्रानुलेपनीवर्तिः वर्णकं स्याद्विलेपनम्। पदानि पश्यामः। कर्दमः यक्षकर्दमः इत्युक्ते लेपविशेषः अकारान्त पुंलिङ्ग यक्षकर्दम मूलशब्दः। अनन्तरं गात्रानुलेपनी ईकारान्त स्त्रीलिङ्ग गात्रानुलेपनी मूलशब्दः। गात्रानुलेपनी इत्युक्ते गात्रानुलेपयोग्य सुगन्धि द्रव्यम्। गात्रानुलेपयोग्य सुगन्धि द्रव्यम्। तस्य अर्थे अन्यानि पदानि पश्यामः। वर्तिः इकारान्त स्त्रीलिङ्ग वर्ति मूलशब्दः। वर्णकम् अकारान्त नपुंसकलिङ्ग वर्णक मूलशब्दः। विलेपनम् अकारान्त नपुंसकलिङ्ग विलेपन मूलशब्दः। पुनः द्विवारं शृणुमः। गात्रानुलेपनी वर्तिः वर्णकं विलेपनं समानार्थकाः। पुनः शृणुमः द्विवारं। कर्पूरागरुकस्तूरी कक्कोलैर्यक्षगर्दभः गात्रानुलेपनीवर्तिः वर्णकं स्याद्विलेपनम्। कर्पूरागरुकस्तूरी कक्कोलैर्यक्षगर्दभः गात्रानुलेपनीवर्तिः वर्णकं स्याद्विलेपनम्। इदानीं वयम् एकं क्रीडां क्रीडामः। क्षम्यताम्।
ओ क्षम्यतां, पुनः शेरिङ्ग् करिष्यामि। अत्र लागिन् करणीयम्, अहं विस्मृतवती, क्षम्यताम्। ओके, अस्तु, इदानीम् अहं पुनः शेरिङ्ग् कल्पयामि। अनन्तरं ये क्रीडितुम् इच्छन्ति कृपया kahoot.it जालसूत्रे गत्वा सङ्ख्याम् अत्र स्थापयन्तु कृपया। अस्तु, सङ्ख्या अस्ति kahoot.it मध्ये, कृपया सर्वे गत्वा 174965 एतत् सङ्ख्या योजयित्वा कृपया आगच्छन्तु। अस्तु, ये क्रीडितुम् इच्छन्ति ते सर्वे आगतवन्तः इति चिन्तयामि। अग्रे गच्छामः। मृगनाभिः मृगमदः पदयोः अर्थः कः? सम्यक्, कस्तूरी। मृगनाभिः मृगमदः कस्तूरी समानार्थकाः। एतेषु वर्गेषु कः वर्गः द्वितीये काण्डे नास्ति? अस्तु, वारिवर्गः प्रथमे काण्डे अस्ति। एतेषु पदेषु कस्य पदस्य अर्थः सुगन्ध द्रव्यभेदः? अस्तु, लोहम् पदस्य अर्थः सुगन्धद्रव्यभेदः नास्ति। कस्य पदस्य अर्थः कर्पूरम्? यदि उत्तरं न जानन्ति चेत् किमपि शृणोतु कृपया, किमपि उत्तरं शृणोतु कृपया। अस्तु, अत्र सर्वे कर्पूरम् इति पदस्य अपरनामानि पर्यायवाच्यपदानि एव। अनन्तरम् अन्तिमं प्रश्नं पश्यामः। कस्य पदस्य अर्थः सरलद्रवः? अस्तु, सम्यक्, सर्वे सम्यक् क्रीडितवन्तः। अभिनन्दनानि सर्वेभ्यः। अस्तु, समापयामः।
अभिनन्दनानि सर्वेभ्यः। अस्तु, ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। इदानीं कथामाला कार्यक्रमः भविष्यति, कृपया सर्वे अत्रैव स्थित्वा शृण्वन्तु। धन्यवादः सर्वेभ्यः। पुनर्मिलामः। धन्यवादाः भगिनी।